अथ स्तोत्रम् ओङ्कारं बिन्दुं सायुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः नमन्ते ऋषयो देवा नमन्त्यप्सर्साङ्गणः नरा नमन्ति देवेशम् नकाराय नमो नमः महादेवं महात्मानं महाध्यानं परायणं महापापा हरं देवं मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारकम् शिवामेका पदम नितियम शिकाराय नमो नमः वाहनं वृषभो यस्य वासुकी कंठभूषणं बामे शक्ति धरम देवं यकाराय नमो नमः यत्र स्थितो देवः सत्त्वव्यापी महेश्वरः यो गुरुः स देवानां यकाराय नमो नमः षडक्षरामिदं स्तोत्रं याः पठि सन्निधौ शिवालोकामवाप्नोति शिवेन सह मोदते ओङ्कारं बिन्दुं सयुक्तं द्वितीयं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओङ्काराय नमो नमः नमन्ति ऋषयो देवा नमन्त्यप्युप्सरसां गणाः नमन्त्या पस रसं गणाः नमन्त्यप्सर नमन्त्यप्सर् रसं गणाः नमन्त्यप्स नमन्त्या सर्सां गणाः नमन्ति ऋषयो देवानमन्त्यप्सरसां गणाः नरा नमन्ते देवेशं नकाराय नमो नमः महादेवं महात्मानं महाध्यानं परायणं महापापाहरं देवं, महा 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 देवं मकाराय नमो नमः शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवामेकापदं नित्यम् शिकाराय नमो नमः वाहनं वृषभोयसि या वासुकीः कण्ठभूषणं वामेषतिधरं देवं यकाराय नमो नमः यत्र यत्रास्तितो देवः सर्वं व्यापि महेश्वराः यो गुरोः स यकाराय नमो नमः षडक्षरामिदं स्तोत्रं याः पढिक्षिप् सन्निधौ शिवालोकामवाप्नोति शिवेन सह मोदते जय जया श्री शिवा षडक्षरास्तोत्रमन्त्रं भगवते चरणारविन्दयः अर्पणमस्तु